अथातो नस्य विधिमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। ऊर्ध्वजत्रुविकारेषु विशेषान्नस्य मिष्यते। नासा हि शिरसो द्वारं। तेन तद्व्याप्य हन्ति तान्। ऊर्ध्वजत्रुविकारेषु विशेषान्नस्य मिष्यते। नासा हि शिरसो द्वारं तेन तद्व्याप्य हन्ति तान्। ऊर्ध्वजत्रुविकारेषु विशेषान्नस्य मिष्यते। नासा हि शिरसो द्वारं तेन तद्व्याप्य हन्ति तान्। ऊर्ध्वजत्रुविकारेषु विशेषान्नस्य मिष्यते। नासा हि शिरसो द्वारं तेन तद्व्याप्य हन्ति तान्। विरेचनं बृंहणं च। शमनं च त्रिधापि तत्। विरेचनं शिरःशूल। जाड्यस्यन्दगलामये। विरेचनं बृंहणं च शमनं च त्रिधापि तत्। विरेचनं बृंहणं च शमनं च त्रिधापि तत्। विरेचनं शिरःशूलजाड्यस्यन्दगलामये। विरेचनं शिरःशूलजाड्यस्यन्दगलामये। विरेचनं बृंहणं च शमनं च त्रिधापि तत्। विरेचनं शिरःशूलजाड्यस्यन्दगलामये। विरेचनं बृंहणं च शमनं च त्रिधापि तत्। विरेचनं शिरःशूलजाड्यस्यन्दगलामये। शोफगण्डकृमिग्रन्थि। शोफगण्डकृमिग्रन्थि। कुष्ठापस्मारपीनसे। कुष्ठापस्मारपीनसे। बृंहणं वातजे शूले। बृंहणं वातजे शूले। सूर्यावर्ते स्वरक्षये। सूर्यावर्ते स्वरक्षये। शोफगण्डकृमिग्रन्थि कुष्ठापस्मारपीनसे। शोफगण्डकृमिग्रन्थि कुष्ठापस्मारपीनसे। बृंहणं वातजे शूले सूर्यावर्ते स्वरक्षये। बृंहणं वातजे शूले सूर्यावर्ते स्वरक्षये। शोफगण्डकृमिग्रन्थि कुष्ठापस्मारपीनसे। बृंहणं वातजे शूले सूर्यावर्ते स्वरक्षये। शोफगण्डकृमिग्रन्थि कुष्ठापस्मारपीनसे। बृंहणं वातजे शूले सूर्यावर्ते स्वरक्षये। नासास्य शोषे वाक्सङ्गे। नासास्य शोषे वाक्सङ्गे। कृच्छ्रबोधेव बाहुके। कृच्छ्रबोधेव बाहुके। शमनं नीलिकाव्यङ्ग। शमनं नीलिकाव्यङ्ग। केशदोषाक्षिराजिषु। केशदोषाक्षिराजिषु। नासास्य शोषे वाक्सङ्गे कृच्छ्रबोधेव बाहुके। नासास्य शोषे वाक्सङ्गे कृच्छ्रबोधेव बाहुके। शमनं नीलिकाव्यङ्गकेशदोषाक्षिराजिषु। शमनं नीलिकाव्यङ्गकेशदोषाक्षिराजिषु। नासास्य शोषे वाक्सङ्गे कृच्छ्रबोधेव बाहुके। शमनं नीलिकाव्यङ्गकेशदोषाक्षिराजिषु। नासास्य शोषे वाक्सङ्गे कृच्छ्रबोधेव बाहुके। शमनं नीलिकाव्यङ्गकेशदोषाक्षिराजिषु। यथा स्वं यौगिकैः स्नेहैः। यथा स्वं यौगिकैः स्नेहैः। यथा स्वं च प्रसाधितैः। यथा स्वं च प्रसाधितैः। कल्कक्वाथादिभिश्चाद्यं। कल्कक्वाथादिभिश्चाद्यं। मधुपट्वासवैरपि। मधुपट्वासवैरपि। यथा स्वं यौगिकैः स्नेहैर्यथा स्वं च प्रसाधितैः। यथा स्वं यौगिकैः स्नेहैर्यथा स्वं च प्रसाधितैः। कल्कक्वाथादिभिश्चाद्यं मधुपट्वासवैरपि। कल्कक्वाथादिभिश्चाद्यं मधुपट्वासवैरपि। यथा स्वं यौगिकैः स्नेहैर्यथा स्वं च प्रसाधितैः। कल्कक्वाथादिभिश्चाद्यं मधुपट्वासवैरपि। यथा स्वं यौगिकैः स्नेहैर्यथा स्वं च प्रसाधितैः। कल्कक्वाथादिभिश्चाद्यं मधुपट्वासवैरपि। ब्रह्मणं धन्वमांसोत्थ। ब्रह्मणं धन्वमांसोत्थ। रसासृक्खपुरैरपि। रसासृक्खपुरैरपि। शमनं योजयेत् पूर्वैः। शमनं योजयेत् पूर्वैः। क्षीरेण सलिलेन वा। क्षीरेण सलिलेन वा। ब्रह्मणं धन्वमांसोत्थ रसासृक्खपुरैरपि। ब्रह्मणं धन्वमांसोत्थ रसासृक्खपुरैरपि। शमनं योजयेत् पूर्वैः क्षीरेण सलिलेन वा। शमनं योजयेत् पूर्वैः क्षीरेण सलिलेन वा। ब्रह्मणं धन्वमांसोत्थ रसासृक्खपुरैरपि। शमनं योजयेत् पूर्वैः क्षीरेण सलिलेन वा। ब्रह्मणं धन्वमांसोत्थ रसासृक्खपुरैरपि। शमनं योजयेत् पूर्वैः क्षीरेण सलिलेन वा। मर्षश्च प्रतिमर्षश्च। मर्षश्च प्रतिमर्षश्च। द्विधा स्नेहोऽत्र मात्रया। द्विधा स्नेहोऽत्र मात्रया। कल्काद्यैरवपीडस्तु। कल्काद्यैरवपीडस्तु। सतीक्ष्णैर्मूर्धरेचनः। सतीक्ष्णैर्मूर्धरेचनः। मर्षश्च प्रतिमर्षश्च द्विधा स्नेहोऽत्र मात्रया। मर्षश्च प्रतिमर्षश्च द्विधा स्नेहोऽत्र मात्रया। कल्काद्यैरवपीडस्तु सतीक्ष्णैर्मूर्धरेचनः। कल्काद्यैरवपीडस्तु सतीक्ष्णैर्मूर्धरेचनः। मर्षश्च प्रतिमर्षश्च द्विधा स्नेहोऽत्र मात्रया। कल्काद्यैरवपीडस्तु सतीक्ष्णैर्मूर्धरेचनः। मर्षश्च प्रतिमर्षश्च द्विधा स्नेहोऽत्र मात्रया। कल्काद्यैरवपीडस्तु सतीक्ष्णैर्मूर्धरेचनः। ध्मानं विरेचनश्चूर्णः। ध्मानं विरेचनश्चूर्णः। युञ्ज्यात्तं मुखवायुना। युञ्ज्यात्तं मुखवायुना। षडङ्गुलद्विमुखया। षडङ्गुलद्विमुखया। नाड्या भेषजगर्भया। नाड्या भेषजगर्भया। मानं विरेचनश्चूर्णो युञ्ज्यात्तं मुखवायुना। मानं विरेचनश्चूर्णो युञ्ज्यात्तं मुखवायुना। षडङ्गुलद्विमुखया नाड्या भेषजगर्भया। षडङ्गुलद्विमुखया नाड्या भेषजगर्भया। मानं विरेचनश्चूर्णो युञ्ज्यात्तं मुखवायुना। षडङ्गुलद्विमुखया नाड्या भेषजगर्भया। ध्मानं विरेचनश्चूर्णो युञ्ज्यात्तं मुखवायुना। षडङ्गुलद्विमुखया नाड्या भेषजगर्भया। स हि भूरितरं दोषं। स हि भूरितरं दोषं। चूर्णत्वादपकर्षति। चूर्णत्वादपकर्षति। प्रदेशिन्यङ्गुलीपर्व। प्रदेशिन्यङ्गुलीपर्व। द्वयान्मग्नसमुद्धृतात्। द्वयान्मग्नसमुद्धृतात्। स हि भूरितरं दोषं चूर्णत्वादपकर्षति। स हि भूरितरं दोषं चूर्णत्वादपकर्षति। प्रदेशिन्यङ्गुलीपर्वद्वयान्मग्नसमुद्धृतात्। प्रदेशिन्यङ्गुलीपर्वद्वयान्मग्नसमुद्धृतात्। स हि भूरितरं दोषं चूर्णत्वादपकर्षति। प्रदेशिन्यङ्गुलीपर्वद्वयान्मग्नसमुद्धृतात्। स हि भूरितरं दोषं चूर्णत्वादपकर्षति। प्रदेशिन्यङ्गुलीपर्वद्वयान्मग्नसमुद्धृतात्। यावत् पतत्यसौ बिन्दुः। यावत् पतत्यसौ बिन्दुः। दशाष्टौ षट्क्रमेण ते। दशाष्टौ षट्क्रमेण ते। मर्षस्योत्कृष्टमध्योनाः। मर्षस्योत्कृष्टमध्योनाः। मात्रास्ता एव चक्रमात्। मात्रास्ता एव चक्रमात्। यावत् पतत्यसौ बिन्दुर्दशाष्टौ षट्क्रमेण ते। यावत् पतत्यसौ बिन्दुर्दशाष्टौ षट्क्रमेण ते। मर्षस्योत्कृष्टमध्योना मात्रास्ता एव चक्रमात्। मर्षस्योत्कृष्टमध्योना मात्रास्ता एव चक्रमात्। यावत् पतत्यसौ बिन्दुर्दशाष्टौ षट्क्रमेण ते। मर्षस्योत्कृष्टमध्योना मात्रास्ता एव चक्रमात्। यावत् पतत्यसौ बिन्दुर्दशाष्टौ षट्क्रमेण ते। मर्षस्योत्कृष्टमध्योना मात्रास्ता एव चक्रमात्। बिन्दुद्वयोनाः कल्कादेः। बिन्दुद्वयोनाः कल्कादेः। योजयेन्न तु नावनम्। योजयेन्न तु नावनम्। तोयमद्यगरस्नेह। तोयमद्यगरस्नेह। पीतानां पातुमिच्छताम्। पीतानां पातुमिच्छताम्। बिन्दुद्वयोनाः कल्कादेर्योजयेन्न तु नावनम्। बिन्दुद्वयोनाः कल्कादेर्योजयेन्न तु नावनम्। तोयमद्यगरस्नेह पीतानां पातुमिच्छताम्। तोयमद्यगरस्नेह पीतानां पातुमिच्छताम्। बिन्दुद्वयोनाः कल्कादेर्योजयेन्न तु नावनम्। तोयमद्यगरस्नेह पीतानां पातुमिच्छताम्। बिन्दुद्वयोनाः कल्कादेर्योजयेन्न तु नावनम्। तोयमद्यगरस्नेह पीतानां पातुमिच्छताम्। भुक्तभक्तशिरस्नात। भुक्तभक्तशिरस्नात। स्नातुकामसृतासृजाम्। स्नातुकामसृतासृजाम्। नवपीनसवेगार्त। नवपीनसवेगार्त। सूतिकाश्वासकासिनाम्। सूतिकाश्वासकासिनाम्। भुक्तभक्तशिरस्नात स्नातुकामसृतासृजाम्। भुक्तभक्तशिरस्नात स्नातुकामसृतासृजाम्। नवपीनसवेगार्त सूतिकाश्वासकासिनाम्। नवपीनसवेगार्त सूतिकाश्वासकासिनाम्। भुक्तभक्तशिरस्नात स्नातुकामसृतासृजाम्। नवपीनसवेगार्त सूतिकाश्वासकासिनाम्। भुक्तभक्तशिरस्नात स्नातुकामसृतासृजाम्। नवपीनसवेगार्त सूतिकाश्वासकासिनाम्। शुद्धानां दत्तबस्तीनां। शुद्धानां दत्तबस्तीनां। तथा नार्तवदुर्दिने। तथा नार्तवदुर्दिने। अन्यत्रात्यैकाद्व्याधेः। अन्यत्रात्यैकाद्व्याधेः। अथ नस्यं प्रयोजयेत्। अथ नस्यं प्रयोजयेत्। शुद्धानां दत्तबस्तीनां तथा नार्तवदुर्दिने। शुद्धानां दत्तबस्तीनां तथा नार्तवदुर्दिने। अन्यत्रात्यैकाद्व्याधेरथ नस्यं प्रयोजयेत्। अन्यत्रात्यैकाद्व्याधेरथ नस्यं प्रयोजयेत्। शुद्धानां दत्तबस्तीनां तथा नार्तवदुर्दिने। अन्यत्रात्यैकाद्व्याधेरथ नस्यं प्रयोजयेत्। शुद्धानां दत्तबस्तीनां तथा नार्तवदुर्दिने। अन्यत्रात्यैकाद्व्याधेरथ नस्यं प्रयोजयेत्। प्रातश्लेष्मणि मध्याह्ने। प्रातश्लेष्मणि मध्याह्ने। पित्ते सायं निशोश्चले। पित्ते सायं निशोश्चले। स्वस्थवृत्ते तु पूर्वाह्णे। स्वस्थवृत्ते तु पूर्वाह्णे। शरत्कालवसन्तयोः। शरत्कालवसन्तयोः। प्रातः श्लेष्मणि मध्याह्ने पित्ते सायं निशोश्चले। प्रातः श्लेष्मणि मध्याह्ने पित्ते सायं निशोश्चले। स्वस्थवृत्ते तु पूर्वाह्ने शरत्कालवसन्तयोः। स्वस्थवृत्ते तु पूर्वाह्ने शरत्कालवसन्तयोः। प्रातः श्लेष्मणि मध्याह्ने पित्ते सायं निशोश्चले। स्वस्थवृत्ते तु पूर्वाह्ने शरत्कालवसन्तयोः। प्रातः श्लेष्मणि मध्याह्ने पित्ते सायं निशोश्चले। स्वस्थवृत्ते तु पूर्वाह्ने शरत्कालवसन्तयोः। शीते मध्यं दिने ग्रीष्मे। शीते मध्यं दिने ग्रीष्मे। सायं वर्षासु सातपे। सायं वर्षासु सातपे। वाताभिभूते शिरसि। वाताभिभूते शिरसि। हिध्मायामपतानके। हिध्मायामपतानके। शीते मध्यं दिने ग्रीष्मे सायं वर्षासु सातपे। शीते मध्यं दिने ग्रीष्मे सायं वर्षासु सातपे। वाताभिभूते शिरसि हिध्मायामपतानके। वाताभिभूते शिरसि हिध्मायामपतानके। शीते मध्यं दिने ग्रीष्मे सायं वर्षासु सातपे। वाताभिभूते शिरसि हिध्मायामपतानके। शीते मध्यं दिने ग्रीष्मे सायं वर्षासु सातपे। वाताभिभूते शिरसि हिध्मायामपतानके। मन्यास्तम्भे स्वरभ्रंशे। मन्यास्तम्भे स्वरभ्रंशे। सायं प्रातर्दिने दिने। सायं प्रातर्दिने दिने। एकाहान्तरमन्यत्र। एकाहान्तरमन्यत्र। सप्ताहं च तदाचरेत्। सप्ताहं च तदाचरेत्। मन्यास्तम्भे स्वरभ्रंशे सायं प्रातर्दिने दिने। मन्यास्तम्भे स्वरभ्रंशे सायं प्रातर्दिने दिने। एकाहान्तरमन्यत्र सप्ताहं च तदाचरेत्। एकाहान्तरमन्यत्र सप्ताहं च तदाचरेत्। मन्यास्तम्भे स्वरभ्रंशे सायं प्रातर्दिने दिने। एकाहान्तरमन्यत्र सप्ताहं च तदाचरेत्। मन्यास्तम्भे स्वरभ्रंशे सायं प्रातर्दिने दिने। एकाहान्तरमन्यत्र सप्ताहं च तदाचरेत्। स्निग्धस्विन्नोत्तमाङ्गस्य। स्निग्धस्विन्नोत्तमाङ्गस्य। प्राकृतावश्यकस्य च। प्राकृतावश्यकस्य च। निवातशयनस्थस्य। निवातशयनस्थस्य। जत्रूर्ध्वं स्वेदयेत् पुनः। जत्रूर्ध्वं स्वेदयेत् पुनः। स्निग्धस्विन्नोत्तमाङ्गस्य प्राकृतावश्यकस्य च। स्निग्धस्विन्नोत्तमाङ्गस्य प्राकृतावश्यकस्य च। निवातशयनस्थस्य जत्रूर्ध्वं स्वेदयेत् पुनः। निवातशयनस्थस्य जत्रूर्ध्वं स्वेदयेत् पुनः। स्निग्धस्विन्नोत्तमाङ्गस्य प्राकृतावश्यकस्य च। निवातशयनस्थस्य जत्रूर्ध्वं स्वेदयेत् पुनः। स्निग्धस्विन्नोत्तमाङ्गस्य प्राकृतावश्यकस्य च। निवातशयनस्थस्य जत्रूर्ध्वं स्वेदयेत् पुनः। अथोत्तानर्जुदेहस्य। अथोत्तानर्जुदेहस्य। पाणिपादे प्रसारिते। पाणिपादे प्रसारिते। किञ्चिदुन्नतपादस्य। किञ्चिदुन्नतपादस्य। किञ्चिन्मूर्धनि नामिते। किञ्चिन्मूर्धनि नामिते। अथोत्तानर्जुदेहस्य पाणिपादे प्रसारिते। अथोत्तानर्जुदेहस्य पाणिपादे प्रसारिते। किञ्चिदुन्नतपादस्य किञ्चिन्मूर्धनि नामिते। किञ्चिदुन्नतपादस्य किञ्चिन्मूर्धनि नामिते। अथोत्तानर्जुदेहस्य पाणिपादे प्रसारिते। किञ्चिदुन्नतपादस्य किञ्चिन्मूर्धनि नामिते। अथोत्तानर्जुदेहस्य पाणिपादे प्रसारिते। किञ्चिदुन्नतपादस्य किञ्चिन्मूर्धनि नामिते। नासापुटं पिधायैकं। नासापुटं पिधायैकं। पर्यायेण निषेचयेत्। पर्यायेण निषेचयेत्। उष्णाम्बुतप्तं भैषज्यं। उष्णाम्बुतप्तं भैषज्यं। प्रणाड्या पिचुनाथवा। प्रणाड्या पिचुनाथवा। नासापुटं पिधायैकं पर्यायेण निषेचयेत्। नासापुटं पिधायैकं पर्यायेण निषेचयेत्। उष्णाम्बुतप्तं भैषज्यं प्रणाड्या पिचुनाथवा। उष्णाम्बुतप्तं भैषज्यं प्रणाड्या पिचुनाथवा। नासापुटं पिधायैकं पर्यायेण निषेचयेत्। उष्णाम्बुतप्तं भैषज्यं प्रणाड्या पिचुनाथवा। नासापुटं पिधायैकं पर्यायेण निषेचयेत्। उष्णाम्बुतप्तं भैषज्यं प्रणाड्या पिचुनाथवा। दत्ते पादतलस्कन्ध। दत्ते पादतलस्कन्ध। हस्तकर्णादिमर्दयेत्। हस्तकर्णादिमर्दयेत्। शनैरुच्छिद्य निष्ठीवेत्। शनैरुच्छिद्य निष्ठीवेत्। पार्श्वयोरुभयोस्ततः। पार्श्वयोरुभयोस्ततः। दत्ते पादतलस्कन्ध हस्तकर्णादिमर्दयेत्। दत्ते पादतलस्कन्ध हस्तकर्णादिमर्दयेत्। शनैरुच्छिद्य निष्ठीवेत्। पार्श्वयोरुभयोस्ततः। शनैरुच्छिद्य निष्ठीवेत्। पार्श्वयोरुभयोस्ततः। दत्ते पादतलस्कन्ध हस्तकर्णादिमर्दयेत्। शनैरुच्छिद्य निष्ठीवेत्। पार्श्वयोरुभयोस्ततः। दत्ते पादतलस्कन्ध हस्तकर्णादिमर्दयेत्। शनैरुच्छिद्य निष्ठीवेत्। पार्श्वयोरुभयोस्ततः। आभेषजक्षया देवम्। आभेषजक्षया देवम्। द्विस्त्रिर्वानस्यमाचरेत्। द्विस्त्रिर्वानस्यमाचरेत्। मूर्छायां शीततो येन। मूर्छायां शीततो येन। सिञ्चेत् परिहरन् शिरः। सिञ्चेत् परिहरन् शिरः। आभेषजक्षया देवं द्विस्त्रिर्वानस्यमाचरेत्। आभेषजक्षया देवं द्विस्त्रिर्वानस्यमाचरेत्। मूर्छायां शीततो येन सिञ्चेत् परिहरन् शिरः। मूर्छायां शीततो येन सिञ्चेत् परिहरन् शिरः। आभेषजक्षया देवं द्विस्त्रिर्वानस्यमाचरेत्। मूर्छायां शीततो येन सिञ्चेत् परिहरन् शिरः। आभेषजक्षया देवं द्विस्त्रिर्वानस्यमाचरेत्। मूर्छायां शीततो येन सिञ्चेत् परिहरन् शिरः। स्नेहं विरेचनस्यान्ते। स्नेहं विरेचनस्यान्ते। दद्याद्दोषाद्यपेक्षया। दद्याद्दोषाद्यपेक्षया। नस्यान्ते वाक्षतं तिष्ठेत्। नस्यान्ते वाक्षतं तिष्ठेत्। उत्तानो धारयेत्ततः। उत्तानो धारयेत्ततः। स्नेहं विरेचनस्यान्ते दद्याद्दोषाद्यपेक्षया। स्नेहं विरेचनस्यान्ते दद्याद्दोषाद्यपेक्षया। नस्यान्ते वाक्षतं तिष्ठेदुत्तानो धारयेत्ततः। नस्यान्ते वाक्षतं तिष्ठेदुत्तानो धारयेत्ततः। स्नेहं विरेचनस्यान्ते दद्याद्दोषाद्यपेक्षया। नस्यान्ते वाक्षतं तिष्ठेदुत्तानो धारयेत्ततः। स्नेहं विरेचनस्यान्ते दद्याद्दोषाद्यपेक्षया। नस्यान्ते वाक्षतं तिष्ठेदुत्तानो धारयेत्ततः। धूमं पीत्वा कवोष्णाम्बु। धूमं पीत्वा कवोष्णाम्बु। कबलान् कण्ठशुद्धये। कबलान् कण्ठशुद्धये। सम्यक् स्निग्धे सुखोच्छ्वास। सम्यक् स्निग्धे सुखोच्छ्वास। स्वप्नबोधाक्षपाटवम्। स्वप्नबोधाक्षपाटवम्। धूमं पीत्वा कवोष्णाम्बु कबलान् कण्ठशुद्धये। धूमं पीत्वा कवोष्णाम्बु कबलान् कण्ठशुद्धये। सम्यक् स्निग्धे सुखोच्छ्वास स्वप्नबोधाक्षपाटवम्। सम्यक् स्निग्धे सुखोच्छ्वास स्वप्नबोधाक्षपाटवम्। धूमं पीत्वा कवोष्णाम्बु कबलान् कण्ठशुद्धये। सम्यक् स्निग्धे सुखोच्छ्वास स्वप्नबोधाक्षपाटवम्। धूमं पीत्वा कवोष्णाम्बु कबलान् कण्ठशुद्धये। सम्यक् स्निग्धे सुखोच्छ्वास स्वप्नबोधाक्षपाटवम्। रूक्षे क्षिस्तब्धता शोषः। रूक्षे क्षिस्तब्धता शोषः। नासास्ये मूर्धशून्यता। नासास्ये मूर्धशून्यता। स्निग्धेति कण्डूगुरुता। स्निग्धेति कण्डूगुरुता। प्रसेका रुचिपीनसाः। प्रसेका रुचिपीनसाः। रूक्षे क्षिस्तब्धता शोषो नासास्ये मूर्धशून्यता। रूक्षे क्षिस्तब्धता शोषो नासास्ये मूर्धशून्यता। स्निग्धेति कण्डूगुरुता प्रसेका रुचिपीनसाः। स्निग्धेति कण्डूगुरुता प्रसेका रुचिपीनसाः। रूक्षे क्षिस्तब्धता शोषो नासास्ये मूर्धशून्यता। स्निग्धेति कण्डूगुरुता प्रसेका रुचिपीनसाः। रूक्षे क्षिस्तब्धता शोषो नासास्ये मूर्धशून्यता। स्निग्धेति कण्डूगुरुता प्रसेका रुचिपीनसाः। सुविरिक्तेक्षि लघुता। सुविरिक्तेक्षि लघुता। वक्त्रस्वरविशुद्धयः। वक्त्रस्वरविशुद्धयः। दुर्विरिक्ते गदोद्रेकः। दुर्विरिक्ते गदोद्रेकः। क्षामतातिविरेचिते। क्षामतातिविरेचिते। सुविरिक्तेक्षि लघुता वक्त्रस्वरविशुद्धयः। सुविरिक्तेक्षि लघुता वक्त्रस्वरविशुद्धयः। दुर्विरिक्ते गदोद्रेकः क्षामतातिविरेचिते। दुर्विरिक्ते गदोद्रेकः क्षामतातिविरेचिते। सुविरिक्तेक्षि लघुता वक्त्रस्वरविशुद्धयः। दुर्विरिक्ते गदोद्रेकः क्षामतातिविरेचिते। सुविरिक्तेक्षि लघुता वक्त्रस्वरविशुद्धयः। दुर्विरिक्ते गदोद्रेकः क्षामतातिविरेचिते। प्रतिमर्शः क्षतक्षाम। प्रतिमर्शः क्षतक्षाम। बालवृद्धसुखात्मसु। बालवृद्धसुखात्मसु। प्रयोज्योकालवर्षेऽपि। प्रयोज्योकालवर्षेऽपि। न त्विष्टो दुष्टपीनसे। न त्विष्टो दुष्टपीनसे। प्रतिमर्शः क्षतक्षाम बालवृद्धसुखात्मसु। प्रतिमर्शः क्षतक्षाम बालवृद्धसुखात्मसु। प्रयोज्योकालवर्षेऽपि न त्विष्टो दुष्टपीनसे। प्रयोज्योकालवर्षेऽपि न त्विष्टो दुष्टपीनसे। प्रतिमर्शः क्षतक्षाम बालवृद्धसुखात्मसु। प्रयोज्योकालवर्षेऽपि न त्विष्टो दुष्टपीनसे। प्रतिमर्शः क्षतक्षाम बालवृद्धसुखात्मसु। प्रयोज्योकालवर्षेऽपि न त्विष्टो दुष्टपीनसे। मद्यपीते बलश्रोत्रे। मद्यपीते बलश्रोत्रे। कृमिदूषितमूर्धनि। कृमिदूषितमूर्धनि। उत्कृष्टोत्क्लिष्टदोषे च। उत्कृष्टोत्क्लिष्टदोषे च। हीनमात्रतया हि सः। हीनमात्रतया हि सः। मद्यपीते बलश्रोत्रे कृमिदूषितमूर्धनि। मद्यपीते बलश्रोत्रे कृमिदूषितमूर्धनि। उत्कृष्टोत्क्लिष्टदोषे च हीनमात्रतया हि सः। उत्कृष्टोत्क्लिष्टदोषे च हीनमात्रतया हि सः। मद्यपीते बलश्रोत्रे कृमिदूषितमूर्धनि। उत्कृष्टोत्क्लिष्टदोषे च हीनमात्रतया हि सः। मद्यपीते बलश्रोत्रे कृमिदूषितमूर्धनि। उत्कृष्टोत्क्लिष्टदोषे च हीनमात्रतया हि सः। निशाहर्भुक्तवान्ताः। निशाहर्भुक्तवान्ताः। स्वप्नाध्वश्रमरेतसाम्। स्वप्नाध्वश्रमरेतसाम्। शिरोभ्यञ्जनगण्डूष। शिरोभ्यञ्जनगण्डूष। प्रस्रावाञ्जनवर्चसाम्। प्रस्रावाञ्जनवर्चसाम्। निशाहर्भुक्तवान्ताः स्वप्नाध्वश्रमरेतसाम्। निशाहर्भुक्तवान्ताः स्वप्नाध्वश्रमरेतसाम्। शिरोभ्यञ्जनगण्डूष प्रस्रावाञ्जनवर्चसाम्। शिरोभ्यञ्जनगण्डूष प्रस्रावाञ्जनवर्चसाम्। निशाहर्भुक्तवान्ताः स्वप्नाध्वश्रमरेतसाम्। शिरोभ्यञ्जनगण्डूष प्रस्रावाञ्जनवर्चसाम्। निशाहर्भुक्तवान्ताः स्वप्नाध्वश्रमरेतसाम्। शिरोभ्यञ्जनगण्डूष प्रस्रावाञ्जनवर्चसाम्। दन्तकाष्ठस्य हासस्य। दन्तकाष्ठस्य हासस्य। योज्योऽन्तेऽसौ द्विबिन्दुकः। योज्योऽन्तेऽसौ द्विबिन्दुकः। पञ्चसुस्रोतसां शुद्धिः। पञ्चसुस्रोतसां शुद्धिः। क्लमनाशस्त्रिषु क्रमात्। क्लमनाशस्त्रिषु क्रमात्। दन्तकाष्ठस्य हासस्य योज्योऽन्तेऽसौ द्विबिन्दुकः। दन्तकाष्ठस्य हासस्य योज्योऽन्तेऽसौ द्विबिन्दुकः। पञ्चसुस्रोतसां शुद्धिः क्लमनाशस्त्रिषु क्रमात्। पञ्चसुस्रोतसां शुद्धिः क्लमनाशस्त्रिषु क्रमात्। दन्तकाष्ठस्य हासस्य योज्योऽन्तेऽसौ द्विबिन्दुकः। पञ्चसुस्रोतसां शुद्धिः क्लमनाशस्त्रिषु क्रमात्। दन्तकाष्ठस्य हासस्य योज्योऽन्तेऽसौ द्विबिन्दुकः। पञ्चसुस्रोतसां शुद्धिः क्लमनाशस्त्रिषु क्रमात्। दृग्बलं पञ्चसु ततः। दृग्बलं पञ्चसु ततः। दन्तदार्ढ्यं मरुच्छमः। दन्तदार्ढ्यं मरुच्छमः। ननस्य मूनसप्ताब्दे। ननस्य मूनसप्ताब्दे। नातीताशीतिवत्सरे। नातीताशीतिवत्सरे। दृग्बलं पञ्चसु ततो दन्तदार्ढ्यं मरुच्छमः। दृग्बलं पञ्चसु ततो दन्तदार्ढ्यं मरुच्छमः। ननस्य मूनसप्ताब्दे नातीताशीतिवत्सरे। ननस्य मूनसप्ताब्दे नातीताशीतिवत्सरे। दृग्बलं पञ्चसु ततो दन्तदार्ढ्यं मरुच्छमः। ननस्य मूनसप्ताब्दे नातीताशीतिवत्सरे। दृग्बलं पञ्चसु ततो दन्तदार्ढ्यं मरुच्छमः। ननस्य मूनसप्ताब्दे नातीताशीतिवत्सरे। न चोनाष्टादशे धूमः। न चोनाष्टादशे धूमः। कबलो नो न पञ्चमे। कबलो नो न पञ्चमे। न शुद्धिरूनदशमे। न शुद्धिरूनदशमे। न चातिक्रान्तसप्ततौ। न चातिक्रान्तसप्ततौ। न चोनाष्टादशे धूमः कबलो नो न पञ्चमे। न चोनाष्टादशे धूमः कबलो नो न पञ्चमे। न शुद्धिरूनदशमे न चातिक्रान्तसप्ततौ। न शुद्धिरूनदशमे न चातिक्रान्तसप्ततौ। न चोनाष्टादशे धूमः कबलो नो न पञ्चमे। न शुद्धिरूनदशमे न चातिक्रान्तसप्ततौ। न चोनाष्टादशे धूमः कवलो नो न पञ्चमे न शुद्धिरू न दशमे न चातिक्रान्तसप्ततौ। आजन्ममरणं शस्तः आजन्ममरणं शस्तः प्रतिमर्शस्तु बस्तिवत् प्रतिमर्शस्तु बस्तिवत् मर्शवच्च गुणान् कुर्यात् मर्शवच्च गुणान् कुर्यात् स हि नित्योपसेवनात् स हि नित्योपसेवनात्। आजन्ममरणं शस्तः प्रतिमर्शस्तु बस्तिवत् आजन्ममरणं शस्तः प्रतिमर्शस्तु बस्तिवत् मर्शवच्च गुणान् कुर्यात् स हि नित्योपसेवनात् मर्शवच्च गुणान् कुर्यात् स हि नित्योपसेवनात्। आजन्ममरणं शस्तः प्रतिमर्शस्तु बस्तिवत् मर्शवच्च गुणान् कुर्यात् स हि नित्योपसेवनात्। आजन्ममरणं शस्तः प्रतिमर्शस्तु बस्तिवत् मर्शवच्च गुणान् कुर्यात् स हि नित्योपसेवनात्। न चात्र यन्त्रणानापि न चात्र यन्त्रणानापि व्यापद्भ्यो मर्शवद्भयम् व्यापद्भ्यो मर्शवद्भयम्। तैलमेव च नस्यार्थे तैलमेव च नस्यार्थे नित्याभ्यासेन शस्यते नित्याभ्यासेन शस्यते। न चात्र यन्त्रणानापि व्यापद्भ्यो मर्शवद्भयम् न चात्र यन्त्रणानापि व्यापद्भ्यो मर्शवद्भयम्। तैलमेव च नस्यार्थे नित्याभ्यासेन शस्यते तैलमेव च नस्यार्थे नित्याभ्यासेन शस्यते। न चात्र यन्त्रणानापि व्यापद्भ्यो मर्शवद्भयम् तैलमेव च नस्यार्थे नित्याभ्यासेन शस्यते। न चात्र यन्त्रणानापि व्यापद्भ्यो मर्शवद्भयम् तैलमेव च नस्यार्थे नित्याभ्यासेन शस्यते। शिरसश्लेष्मधामत्वात् शिरसश्लेष्मधामत्वात् स्नेहास्वस्थस्य नेतरे स्नेहास्वस्थस्य नेतरे। आशुकृच्चिरकारित्वम् आशुकृच्चिरकारित्वम् गुणोत्कर्षापकृष्टता गुणोत्कर्षापकृष्टता। शिरसश्लेष्मधामत्वात् स्नेहास्वस्थस्य नेतरे शिरसश्लेष्मधामत्वात् स्नेहास्वस्थस्य नेतरे। आशुकृच्चिरकारित्वं गुणोत्कर्षापकृष्टता आशुकृच्चिरकारित्वं गुणोत्कर्षापकृष्टता। शिरसश्लेष्मधामत्वात् स्नेहास्वस्थस्य नेतरे आशुकृच्चिरकारित्वं गुणोत्कर्षापकृष्टता। शिरसश्लेष्मधामत्वात् स्नेहास्वस्थस्य नेतरे आशुकृच्चिरकारित्वं गुणोत्कर्षापकृष्टता। मर्षे च प्रतिमर्षे च मर्षे च प्रतिमर्षे च विशेषो न भवेद्यदि विशेषो न भवेद्यदि। कोमर्षं सपरिहारं कोमर्षं सपरिहारं सापदं च भजेत्ततः सापदं च भजेत्ततः। मर्षे च प्रतिमर्षे च विशेषो न भवेद्यदि मर्षे च प्रतिमर्षे च विशेषो न भवेद्यदि। कोमर्षं सपरिहारं सापदं च भजेत्ततः कोमर्षं सपरिहारं सापदं च भजेत्ततः। मर्षे च प्रतिमर्षे च विशेषो न भवेद्यदि कोमर्षं सपरिहारं सापदं च भजेत्ततः। मर्षे च प्रतिमर्षे च विशेषो न भवेद्यदि कोमर्षं सपरिहारं सापदं च भजेत्ततः। अच्छपानविचाराख्यौ अच्छपानविचाराख्यौ कुटीवातातपस्थिती कुटीवातातपस्थिती। अन्वासमात्रावस्ती च अन्वासमात्रावस्ती च तद्वदेव विनिर्दिशेत्। तद्वदेव विनिर्दिशेत्। अच्छपानविचाराख्यौ कुटीवातातपस्थिती। अच्छपानविचाराख्यौ कुटीवातातपस्थिती। अन्वासमात्रा बस्ती च तद्वदेव विनिर्दिशेत्। अन्वासमात्रा बस्ती च तद्वदेव विनिर्दिशेत्। अच्छपानविचाराख्यौ कुटीवातातपस्थिती। अन्वासमात्रा बस्ती च तद्वदेव विनिर्दिशेत्। अच्छपानविचाराख्यौ कुटीवातातपस्थिती। अन्वासमात्रा बस्ती च तद्वदेव विनिर्दिशेत्। जीवन्ती जलदेवदारु जलदत्वक्सेव्यगोपीहिमम्। जीवन्ती जलदेवदारु जलदत्वक्सेव्यगोपीहिमम्। दार्वी त्वं मधुकप्लवा गुरुवरी पुण्ड्राह्वबिल्वोत्पलम्। दार्वी त्वं मधुकप्लवा गुरुवरी पुण्ड्राह्वबिल्वोत्पलम्। धावन्यौ सुरभिं स्थिरे कृमिहरं पत्रं त्रुटिं रेणुकाम्। धावन्यौ सुरभिं स्थिरे कृमिहरं पत्रं त्रुटिं रेणुकाम्। किञ्जल्कं कमलाद्बलां शतगुणे दिव्येऽम्भसि क्वाथयेत्। किञ्जल्कं कमलाद्बलां शतगुणे दिव्येऽम्भसि क्वाथयेत्। जीवन्ती जलदेवदारु जलदत्वक्सेव्यगोपीहिमम्। दार्वी त्वं मधुकप्लवा गुरुवरी पुण्ड्राह्वबिल्वोत्पलम्। जीवन्ती जलदेवदारु जलदत्वक्सेव्यगोपीहिमम्। दार्वी त्वं मधुकप्लवा गुरुवरी पुण्ड्राह्वबिल्वोत्पलम्। धावन्यौ सुरभिं स्थिरे कृमिहरं पत्रं त्रुटिं रेणुकाम्। किञ्जल्कं कमलाद्बलां शतगुणे दिव्येऽम्भसि क्वाथयेत्। धावन्यौ सुरभिं स्थिरे कृमिहरं पत्रं त्रुटिं रेणुकाम्। किञ्जल्कं कमलाद्बलां शतगुणे दिव्येऽम्भसि क्वाथयेत्। जीवन्ती जलदेवदारु जलदत्वक्सेव्यगोपीहिमम्। दार्वी त्वं मधुकप्लवा गुरुवरी पुण्ड्राह्वबिल्वोत्पलम्। धावन्यौ सुरभिं स्थिरे कृमिहरं पत्रं त्रुटिं रेणुकाम्। किञ्जल्कं कमलाद्बलां शतगुणे दिव्येऽम्भसि क्वाथयेत्। जीवन्ती जलदेवदारु जलदत्वक्सेव्यगोपीहिमम्। दार्वी त्वं मधुकप्लवा गुरुवरी पुण्ड्राह्वबिल्वोत्पलम्। धावन्यौ सुरभिं स्थिरे कृमिहरं पत्रं त्रुटिं रेणुकाम्। किञ्जल्कं कमलाद्बलां शतगुणे दिव्येऽम्भसि क्वाथयेत्। तैलाद्रसं दशगुणं परिशेष्य तेन। तैलाद्रसं दशगुणं परिशेष्य तेन। तैलं पचेत सलिलेन दशैव वारान्। तैलं पचेत सलिलेन दशैव वारान्। पाके क्षिपेच्च दशमे सममाजदुग्धम्। पाके क्षिपेच्च दशमे सममाजदुग्धम्। नस्यं महागुणमुशन्त्यणुतैलमेतत्। नस्यं महागुणमुशन्त्यणुतैलमेतत्। तैलाद्रसं दशगुणं परिशेष्य तेन। तैलं पचेत सलिलेन दशैव वारान्। तैलाद्रसं दशगुणं परिशेष्य तेन। तैलं पचेत सलिलेन दशैव वारान्। पाके क्षिपेच्च दशमे सममाजदुग्धं नस्यं महागुणमुशन्त्यणुतैलमेतत्। पाके क्षिपेच्च दशमे सममाजदुग्धं नस्यं महागुणमुशन्त्यणुतैलमेतत्। तैलाद्रसं दशगुणं परिशेष्य तेन तैलं पचेत सलिलेन दशैव वारान्। पाके क्षिपेच्च दशमे सममाजदुग्धं नस्यं महागुणमुशन्त्यणुतैलमेतत्। तैलाद्रसं दशगुणं परिशेष्य तेन तैलं पचेत सलिलेन दशैव वारान्। पाके क्षिपेच्च दशमे सममाजदुग्धं नस्यं महागुणमुशन्त्यणुतैलमेतत्। घनोन्नतप्रसन्नत्वक् घनोन्नतप्रसन्नत्वक् स्कन्धग्रीवास्य वक्षसः स्कन्धग्रीवास्य वक्षसः दृढेन्द्रियास्तपलिताः दृढेन्द्रियास्तपलिताः भवेयुर्नस्य शीलिनः भवेयुर्नस्य शीलिनः। घनोन्नतप्रसन्नत्वक् स्कन्धग्रीवास्य वक्षसः घनोन्नतप्रसन्नत्वक् स्कन्धग्रीवास्य वक्षसः दृढेन्द्रियास्तपलिता भवेयुर्नस्य शीलिनः दृढेन्द्रियास्तपलिता भवेयुर्नस्य शीलिनः। घनोन्नतप्रसन्नत्वक् स्कन्धग्रीवास्य वक्षसः दृढेन्द्रियास्तपलिता भवेयुर्नस्य शीलिनः। घनोन्नतप्रसन्नत्वक् स्कन्धग्रीवास्य वक्षसः दृढेन्द्रियास्तपलिता भवेयुर्नस्य शीलिनः। इति श्रीवैद्यपतिसिंहगुप्तसूनु श्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने नस्य विधिर्नाम विंशोऽध्यायः।